सर्वाणि रूपाणि विचित्र धीरः
वाभिवदन्यदास्ते भ्राता पुरस्ता यमुना जहार शक्र प्रभिद्वान् प्रदिशश्च तस्रः तमेवं विद्वानमृत इह भवति नान्यः पन्था अयनाय विद्यते यज्ञेन यज्ञमयजन्तदेवाः तानि धर्माणि प्रथमान्यासन् तेहनाकं महिमानः सचन्ते यत्र पूर्वे साध्याः सन्ति देवाः ความมีปฏิเรนจะติดแฮชแท็กนะThank you.
सुन्नु हुँदैन नि भाइ, यो त डेन्जर छ। यो त डुबाउँछ छ, यसमा चाहिँ जान्छ।